चंद्रमा वा अपां पुष्पवान् प्रजावान् प्रसमान् भवति यदेवं वेद योपमायतनं वेद आयतनवान् भवति वेदस्य मंत्रपुष्पाञ्जलिं समर्पयामि। दशद्रव्य समायुक्तं सुगंधं सुमनोहरम् आघ्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। नैवेद्यं प्रोक्ष्य देवस्य त्वासविदप्रथमे अश्विनोर्बाहुभ्याः पूष्णोहस्ताभ्याम्। प्राणाय स्वाहा व्यामाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। नारिकेलखण्डद्वय कदलीफलः पूगीफल समायुक्तं नागवल्लीतलेर्युतं कर्पूर्णचूर्ण संयुक्तं ताम्बूलं प्रतिगृह्यताम्। तेङ्गायफलं महानैवेद्यं निवेदयामि। नैवेद्यानन्तरम् आचमनीयं समर्पयामि।